यस्य सकलेन्द्रियवृत्तिमन्ते पश्यन्ति कान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं अहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च एतेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं अहं भजामि। अन्धास्तु कोऽपि शतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवाना सोऽप्यस्ति यत्र पदसिंहविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं अहं भजामि। एको प्रसोदशयितुं जगदण्डकोटिं यशक्तिरस्ति जगदण्डचयाय तन्ता अनन्दान्तरस्थपरमाणुचयान्तरस्थम् गोविन्दमादिपुरुषं अहं भजामि। यद्भावभावितधियोमनुदास्तथैव सम्प्राप्य रूपमहिमासनयानभूषा सुप्तेयमेव निगमाप्रतिजयसुवन्ति गोविन्दमादिपुरुषं अहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिः भावेय एव निजरूपतया कलाभिः भोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं अहं भजामि। प्रेमार्जनं सुरितभक्तिविलोचनेन सन्ताः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्यगुणस्वरूपं गोविन्दमादिपुरुषं अहं